నారాయణీయం దశకం 82. ప్రద్యుమ్నో రౌక్మిణేయః సకలు తవ కళాశంబరేణావృతస్థం హత్వారత్యా సహాప్తో నిజపురమహరద్రుక్మికన్యాం చ ధన్యాం తత్పుత్రోऽథానిరుద్ధో గుణనిధిరవహద్రోచనా రుక్మిపౌత్రీం తత్రోద్వాహే గతస్త్వం న్యవధి ముసలినా రుక్మ్యపి ద్యూతవైరాత్ बाणस्य सा बलिसुतस्य सहस्रबाहोः माहेश्वरस्य महिता दुहिता किलोषा त्वत्पौत्रमेनमनिरुद्धमदृष्टपूर्वं स्वप्नेऽनुभूय भगवन् विरहातुराभूत् योगिन्यतीव कुशला खलु चित्रलेखा तस्याः सखी विलिखति तरुणानशेषान् तत्रा निरुद्धमुषया विदितं निशायाम् आनेष्टयोगबलतो भवतो निकेतात् कन्यापुरे दयितया सुकुमारमन्तं चैनं कथञ्चन बबुन्दुषि सर्वबन्धौ श्रीनारदोक्त तदुदन्तदुरन्तरोषैः त्वं तस्य तु शोणितपुरं यदुभिर्न्यरुन्दाः पुरीपालस्यैलप्रियदुहितु नाथोऽस्य भगवान् समं भूतव्रातैर्यदुबलमशङ्कं निरुरुधे महाप्राणो बाणो झटिति युयुधानेन युयुधे गुहः प्रद्युम्नेन त्वमपि पुरहन्त्रा जगटिषे निरुद्धा शेषास्त्रे मुमुहुषितवास्त्रेण गिरिशे धृता भूता भीताः प्रमथकुलवीरा प्रमथिताः परस्कन्दत्स्कन्दः कुसुमशरबाणै च सचिवः सकुम्बाण्डो बाण्डं नवमिव बलेनासु बिबधे चापानां पञ्चशत्या प्रसवमुपगते चिन्न चापेथ बाणे व्यर्थे याते समेतो ज्वरपतिरसनैर्वचरित्वज्वरेण ज्ञानी स्तुत्वा तदत्वा तव चरितजुषां विश्वज्वरं स्वज्वरोगात् प्रयोऽन्तर्ज्ञानवन्तोऽपि च बहुतमसा रौद्रचेष्टा हि रौद्राः बाणं नानायुधोग्रं पुनरभिपतितं दर्पदोषाद्वितन्वन् निर्लूनाशेषदोषं सपदि बुबुधुषा शङ्करेणोपगीतः तद्वाचा शिष्टबाहु द्वितयमुभयतो निर्भयं तत्प्रियं तं मुक्त्वा तद्दत्तमानो निजपुरमगमः सा निरुद्धः सहोषः मुहुस्तावच्चक्रं वरुणमजयो नन्दहरणे यमं बालानीतौ दवदहनपाने निलसखं विधिं वत्सस्त्येये गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति ते द्विजरुषा कृकलासवपुरर्धम् द्विजरुषा कृकलासवपुर्धरं नृगनृपं त्रिदिवालयमापयन् निजजने द्विजभक्तिमनुत्तमाम् उपदिशन् पवनेश्वर पाहि माम्। नारायण अखिल गुरो भगवन् नमस्ते। सर्वं श्रीकृष्णार्पणमस्तु।